श्रीमद् वाल्मीकिरामायणं सुन्दरकाण्डं सप्तषष्टितमः सर्गः। एवमुक्तस्तु हनुमान् राघवेन महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। इदमुक्तवती देवी जानकी पुरुषशभ पूर्ववृत्तमभिज्ञानं चित्रकूटे यथातथम्। सुखसुप्ता त्वया सार्धं जानकी पूर्वमुक्त वायस सहसोत्पत्य विदधार स्थनान्तरं पर्यायेन च सुप्तस्त्वं देव्यङ्के भरताग्रजः। पुनश्च किल पक्षी स देव्या जनयति व्यथां ततः पुनरुपागम्य विदर्दारभृशं किल ततस्त्वं बोधितस्तस्या शोणितेन समुक्षितः। वायसेन च तेनैवं सततं बाध्यमानया बोधितः किल देव्या त्वं सुखसुप्तः प्ररन्तप। तां च दृष्ट्वा महाबाघो दारितां च स्तनान्तरे आशीविष इह इव कृन्दस्ततौ वाक्यं त्वमूचिवान्। नकाग्रैकेन ते भीरुः भीरुरोदितं वै स्तनान्तरं नकाग्रैकेन ते भीरुरोदितं वै स्तनान्तरं। कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना निरीक्षमाणः सहसा वायसं समुदैक्षताः। नखैः सरुधिरैस्तीक्ष्णैः तामेवाभिमुखं स्थितं सुतः किल स शक्रस्य वाय सपतताम्बरः। धरान्तरगत शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहो कोपसंवर्तिते क्षणः। वायसे त्वं व्यदाः क्रूरां मतिं मतिमताम्बर सदर्भसंस्तरान् गृध्य ब्रह्मास्त्रेण न्ययोजयः। सदीप्त इव वालाग्निर् जज्ज्वालाभिमुखं खगं सत्त्वं प्रदीप्तं चिक्षेप दर्भं च वायसं प्रति ततस्तु वायसं दीप्तः सदर्भोऽनुजगामः। भीतैश्च सम्परित्यक्तः सुरैः सर्वैश्च वायसः त्रिलोकान् सम्परिक्रम्य त्रातारं नाधिगच्छति। पुनर अप्यागतस्तत्र त्वत्सकाशं मरिन्दम त्वं तं निपतितं भूमौ धरण्यां शरणागतं। वदार्हमपि काकुत्स्थ कृपया परिपालयः। मोघमस्त्रं न शक्यं तु कर्तुमित्येव राघव ततस्तस्याक्षि काकस्य हिनास्ति स्म स दक्षिणं वायसत्वां नमस्कृत्य राज्ञो दशरथस्य च। विसृष्टस्तु तदा काकः प्रतिपेदे स्वमालयम् एवमस्त्रविदां श्रेष्ठः सत्त्ववाञ्छीलनावानपि किमर्थम् अस्त्रं रक्षस्सु न योजयसि राघव न दानवा न गन्धर्वा नासुरा न मरुद्गणाः। तव रामरणे शक्तास्तथा प्रतिममासितुं तव वीर्यवत कच्चिन्मयिर यद्यस्मि संभ्रमः। क्षिप्रं सुनियतैर्बाणैर्हन्यतां युधि रावणः। भ्रातुरादेशमाज्ञाय लक्ष्मणो वा परन्तपः स किमर्थं नरवरो न मां रक्षति राघवः। शक्तौ तौ पुरुषव्याघ्रौ वाय्वग्निसम तेजसौ सुराणामपि दुर्दर्शौ किमर्थं मामुपेक्षतः। ममैव दुष्करं किञ्चिन् महदस्ति न संशयः। समत्तौ सहितौ यन्मां न रक्षेते परन्तपौ। वैदेह्या वचनं श्रुत्वा करुणं साधुभाषितं पुनरप्यहमार्यां मनामिदं वचनमब्रवीत्। त्वच्छोकविमुखो रामो देवी सत्येन तेशय
शपे रामे दुःख विभूते च लक्ष्मणः परितप्यते कथञ्चित् भवति दृष्टा न काल परिशोचितुम् इदं मुहूर्तं दुःखानाम् अन्तं द्रक्ष्यति शा भामिनि तावुभौ नरशार्दूलौ राजपुत्रौ परन्तपौ त्वद्दर्शन कृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे रौद्रं रावणं सह बान्धवं राघवस्त्वां वरो वरारोहे स्वपुरीं नयिता ध्रुवं यत्तु रामो विजानीयात् अभिज्ञानमनिन्दिते प्रीतिज सञ्जननं तस्य प्रदातुं तत्त्वमर्हसि साभिदीक्ष्य दिशः सर्वा वेण्युद्ग्रतनमुत्तमं मुक्त्वा वस्त्रददौ मह्यं मणिमेयं महाबल मुक्त्वा वस्त्रददौ मह्यं मणिमेयं महाबल प्रतिगृह्य मणिं दोर्भ्यां तव हेतौ रघुप्रिय शिरसा सम्प्रणं यैनामहम् आगमने त्वरे गमने च कृतोत्साहम् अवेक्ष्य वरवर्णिनि विवर्धमानं च हि मामुवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पगद्गदभाषिणी ममोत्पतन सम्भ्रान्ता शोकवेग समाहता मामुवाच तत सीता सभाग्योऽसि पर महाकपे यद्रक्ष्यसि महाबाहुं रामं कमललोचनं लक्ष्मणं च महाबाहुं देवरं मे यशस्वि सीतयात् एव मुक्तोऽहम् अब्रुवं मैथिलीं तथा पृष्टमारोह मे देवि क्षिप्रं जनकनन्दिनि यावत्ते दर्शयां यद्य ससुग्रीवं स लक्ष्मणं राघवं च महाभागे भर्तारम् असि ते क्षणे साब्रवीन्मां ततो देवि नैष धर्मो महाकपे यत्ते पृष्टं शिषेवेऽहं स्ववशा हरिपुङ्गव पुरा च यदहं वीर स्पृष्टा गात्रेषु रक्षसा तत्राहं किं करिष्यामि कालेनोपनिपीडिता गच्छ त्वं कपिशार्दूल यत्र तौ नृपतेः सुतौ इत्येवं सा समाभाष्य भूयसन्देष्टमास्तिता हनुमन् सिंहसङ्काशौ तावुभौ रामलक्ष्मणौ सुग्रीवं च महामात्यं सर्वान् ब्रूयाज अनामयं यथा च स महाबाहुर् मां तारयति राघवः अस्मादुःखा बभुं सरो दातवा माख्यातुमर्हसि इदं च तीव्रं मम शोकवेगं रक्षोभिरोभिरेभिः परिवर्त्सनं च ब्रूयास्तु रामस्य गतः समीपं शिवश्च ते द्वास्तु हरिप्रवीर एतत्तवार्या नृपसंयता सा सीता वचस्प्रा प्राह विषादपूर्वम् एतच्च बुद्ध्वा गतितो यथा त्वं श्रद्धस्त्व सीतां कुशलं समग्राम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे सप्तषष्टितमः सर्गः।